ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासप्रकरणं पठन्तः स्मः। समासप्रकरणे अपि अव्ययीभावसमासप्रकरणं प्रचलति। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे आदौ तावत् प्राक्कडारात् समासः इत्यत्र विमर्शः कृतः। तत्र उक्तम् आकडारात् इत्येव सिद्धे पुनः प्राक्कडारात् समासः इति वक्तव्यस्य का अपेक्षा अस्ति इति चेत् एकसंज्ञाधिकारे अपि संज्ञाद्वयम् अथवा ततोपि अधिकस्य समावेशार्थम् इत्थम् अत्र सूत्रं कृतं वर्तते इति। किञ्च तत्र पूर्वान्तवद्भावं समाश्रित्य पूर्वं भूतस्सु नाम परिनिष्ठितयोः पूर्वं भूतः इत्यनयोः समासे सति पूर्वान्तवद्भावे परादिवद्भावे सत्यपि काः अनिष्टताः तत्र भवेयुः इत्येतस्मिन् विषये अपि चर्चा कृता। किञ्च तत्र अन्तरङ्गानपि बहिरङ्गो लघुबाधते इति परिभाषया समाधानानि दृष्टानि। ततः सुपोधातुप्रातिपदिकयोः नैव ततः पूर्वं तावत् सह सुपा इति सूत्रं पठितं। प्रकृते तत्र योगविभागः अस्माभिः पठितः। सह इति योगो विभज्यते, सुबन्तं सुबन्तेन सह समस्यते इति प्रथमः सूत्रार्थः कृतः। तत्र उक्तं योगविभागस्य इष्टसिद्ध्यर्थकत्वात् कतिपयतिङन्तोत्तरपदोऽयं समासः इति। सः च छन्दस्येव भवति पर्यभूषयत् इति तत्र उदाहृतं। ततश्च अनुव्यचलत् इति उदाहरणान्तरमपि दृष्टं। ततः सूत्रान्तरं कृतं सुपा सुप्सुपा सह समस्यते इति। ततः मूलेव प्रक्रियायाः समासप्रक्रियायाः ईषद् प्रकारः उक्तः, समासत्वात् प्रातिपदिकत्वम् इति। ततः सुपोधातुप्रातिपदिकयोः इति सूत्रम् अस्माभिः पठितम्। एतयोः अवयवस्य सुपो लुक् स्यात् इति सूत्रस्य अर्थः दृष्टः। भूतपूर्वे चर्ट् इति निर्देशात् भूतशब्दस्य पूर्वनिपातः अत्र भवति एव। वस्तुतः तदेव नाम सुपोधातुप्रातिपदिकयोः इति सूत्रे एव अस्माभिः पठितं यत् परिनिष्ठितानामेव समासः स्यात् तदा का आपत्तिः स्यात् इति। तस्य समाधानमपि अस्माभिः अत्र दृष्टं। समीचीनं। ततः तत्र सुपोधातुप्रातिपदिकयोः इत्यस्य अर्थः दृष्टः। एतयोः अवयवस्य सुपो लुक् स्यात् इति। भूतपूर्वे चरट् इति निर्देशात् भूतशब्दस्य पूर्वनिपातः इति तत्र पठितं। पूर्वं भूतः भूतपूर्वः इति। तदनन्तरं वार्तिकम् अत्र पठितं पठ्यमानं च वर्तते। इवेन समासः विभक्त्यलोपश्च इति। अस्य वार्तिकस्य तत्र अर्थः दृष्टः यत् इवेन समर्थस्य सुबन्तस्य समासः भवति अथवा समर्थं सुबन्तम् इवेन समस्यते, अपि च विभक्त्यलोपः तत्र विभक्तेः लोपोऽपि न भवति इति उक्तं। नाम विभक्तिलोपः सुपोधातुप्रातिपदिकयोः इत्यनेन यः सम्प्राप्तः भवति सोऽयं विभक्तिलोपः नात्र भवति इति भावः। ततः तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र
ततश्च प्रथमानिर्दिष्टं समास उपसर्जनम् इति वक्ष्यमाणोपसर्जनत्वस्य द्वयोः अपि अविशिष्टत्वात् उपसर्जनं पूर्वम् इति अन्यतरस्य पूर्वनिपाते विनिगमनाविरहः इत्यतः आह भूतपूर्वे चरडिति पूर्वं भूतः इति लौकिकविग्रहोऽयम् इत्युक्तं। पूर्वम् इति क्रियाविशेषणं भूतपूर्वः समासत्वेन प्रातिपदिकत्वात् समुदायात् पुनर्यथा यथं सुबुत्पत्तिरिति भावः। इवेनेति इवेत्यव्ययेन सुबन्तस्य समासः सुपोधातु प्रातिपदिको नैव किं कथ्यते सुपोधातु इति लुगभावः इति एतावत्पर्यन्तः व्याख्यागतः भागः अपि अस्माभिः अत्र पठितः। सम्यक् ततः अग्रे अस्माभिः पठनीयं वर्तते। एतावान् विषयः गते पाठे अर्थात् समासप्रकरणस्यास्य द्वितीये पाठे प्रवृत्तः। अधुना तावत् समासेषु अव्ययीभावप्रकरणस्यास्य तृतीयः पाठः आरब्धो भवति। तत्र अग्रे उच्यते पूर्वपदस्य प्रकृतिसिद्धस्वरश्च भवति न तु समासस्वरः इति वक्तव्यम् इत्यर्थः। वार्तिकस्य अर्थविषयः एव प्रचलति। किमर्थमिदं वार्तिकम् आरब्धं वर्तते, किमस्य प्रयोजनं, कुतः अलुगुच्यते, किमुक्तं पूर्वपदस्य प्रकृतिसिद्धस्वरश्च भवति। प्रकृतिस्वरः अत्र भवति, न तु समासस्वरः। समासस्य इत्यनेन तत्र अन्तोदात्तत्वं विधीयते इत्येवं खलु। तत्र स्वरप्रकरणे अग्रे इदं सूत्रम् अस्माभिः पठिष्यते। समासस्य किमुच्यते, समासस्यान्तः उदात्तः भवति इति। राजपुरुषः, ब्रह्मणकम्बलः इत्यादीनि तत्र उदाहरणानि उदाह्रियन्ते। अन्तः उदात्तः स्यात् यज्ञश्रियम् इति कौमुद्यामपि वर्तते। अतः सः न स्यात्, पूर्वपदस्य प्रकृतिस्वरः नाम उदात्तेतरस्वरः तत्र भवेत् इति एतदर्थं, न तु समासस्वरः नाम समासस्वरः न स्यात् इति वक्तव्यम्। एतदर्थम् अत्र एतस्य वार्तिकस्य प्रयोजनं वर्तते। कथयति सहसुपा इति सिद्धे समासविधानम् इव शब्दस्य पूर्वनिपातनिवृत्त्यर्थं। नाम इदं तु सहसुपा इत्यनेनैव खलु सिद्ध्यति स्म। पुनः समासविधानाय वार्तिकं कुतः इति चेत् तदेव इव शब्दस्य, इव इति यः शब्दः वर्तते तस्य पूर्वनिपातः यथा न स्यात्, पूर्वनिपातनिवृत्त्यर्थम् इत्युच्यते। कथयति अन्यथा अत्र इव शब्दस्यापि सुबन्तत्वा अविशेषात् तस्यापि सुबन्तत्वं भवति। यतोहि अव्ययेभ्यः सुबुत्पत्तिः भवति, ततः च लोपः भवति इति अस्माभिः पठितमेव खलु। सुबन्तत्व अविशेषात् समासशास्त्रे प्रथमानिर्दिष्टत्वेन उपसर्जनत्वात् पूर्वनिपातः स्यात् इति। एवं खलु। तर्हि यद् उदाह्रियमाणं वर्तते अधुना जीमूतस्य एव इति न स्यात्, इव जीमूतस्य इति स्यात्, इति सहसुपा इत्येव स्यात्। अथवा तत्र काव्ये उदाहरणं श्रूयते खलु, तत्र वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति खलु उच्यते कालिदासेन। तत्र वागर्थाविव इति प्रयोगसाधुत्वं न स्यात्, इव वागर्थौ इति किमपि अनिष्टं रूपं स्यात्। तदपि उदाहरणमत्र बहुभिः उदाह्रियते। अस्तु, प्रकृते उदाहरणं वर्तते जीमूतस्य इव, जीमूतस्येव इति। अत्र समासः वर्तते। जीमूतस्य इत्यत्र विभक्तेः अलोपः अपि वार्तिकद्वारा विधीयते। सम्यक्।
ततः अग्रे उच्यते अत्र जीमूतशब्दस्य पूर्वपदस्य फिट् स्वरेण अन्तोदात्तत्वमेव न तु समासस्य इति अन्तोदात्तत्वं। सम्यक् किं कथयति पूर्वपदस्य जीमूतस्य इति पूर्वपदं यद् वर्तते फिट् स्वरेण अन्तोदात्तत्वमेव न तु समासस्य अन्तोदात्तत्वं। पूर्वपदं जीमूतस्य इत्यस्ति तस्यैव अन्तोदात्तत्वं भवति। यदि तु अत्र तदेव नाम यत्तु समस्तपदं वर्तते जीमूतस्येव तस्य तु अन्तोदात्तत्वम् अत्र न भवति। तत् फिट् सूत्रम् अग्रे पठिष्यते। कथयति अत्र यथार्थत्वप्रयुक्तः अव्ययीभावस्तु न। यथार्थे अव्ययीभावः भवति अग्रे पठिष्यते। अव्ययं विभक्तिसमीपसमृद्धि इत्यादिना सः तु अत्र नास्ति। कुतः तत्र तस्यैव इति निर्देशात्। तस्यैव इत्यत्रापि प्रयोगः दृश्यते। इव शब्देन सह तस्य इति शब्दः दृश्यते तस्यैव नाम इति निर्देशद्वारा। यदि अव्ययीभावसमासः एव स्यात् तर्हि तु अव्ययस्य पूर्वनिपातः स्यात्। एवं खलु वा न वा? अतः इव इति अव्ययमस्ति चेदपि अत्र अव्ययीभावसमासो न भवति। तत्र पाणिनेः तत्र तस्यैव इत्येव इति ज्ञापकम् इति निर्देशः तत्र प्रमाणं भवति इति। अव्ययीभावः नास्ति इत्येतदर्थम्। अतः केवलसमासकोटौ एव अयं समासः अपि अन्तर्भावयितुं शक्यः। कथयति क्वाचित् कश्चायन् समासः इति। अयं समासः सार्वत्रिकः नास्ति, क्वचिदेव भवति। विशिष्य स्वरादिप्रयोजनं निधायैव एषा समासपरिकल्पना क्रियते। अत एव बह्वृचाः एव पदपाठे अवगृह्णन्ति, याजुषास्तु भिन्ने एव पदे पठन्ति इति। बह्वृचाः ये वर्तन्ते ते पदपाठे अत्र अवगृह्णन्ति, पृथक्तया कृत्वा लिखन्ति। याजुषास्तु भिन्ने एव पदे पठन्ति। याजुषाः तत्र भिन्नपदत्वेनैव अस्य पाठं कुर्वन्ति। बह्वृचाः ये वर्तन्ते ते तु अत्र समासः वर्तते, ततः परम् अस्य अवग्रहादिकं सर्वं कुर्वन्ति, विग्रहादिकं सर्वं कुर्वन्ति। अन्ये याजुषास्तु नैव अत्र भिन्नपदं वर्तते, समासः नास्ति इति अभिप्रयन्ति इति भावः। उद्बाहुरिव वामनः इत्यादि व्यस्तप्रयोगाश्च सङ्गच्छन्ते। उद्बाहुरिव अत्र व्यस्तप्रयोगः एव वर्तते, तत्र समासः नास्ति इति उच्यते। हरीतकीं भुङ्क्ष्वराजन्मातेव हितकारिणीम् इति क्वचित् काव्यस्य श्लोकः कथयति। इत्यत्र तु मातरम् इव भवितव्यम् इति अर्थः अत्र अवगन्तव्यः। तिङ्समानाधिकरणे प्रथमा अभिहिते प्रथमा इति वार्तिकस्वारस्येन प्रथमायाः कारकविभक्तित्व उक्तिपरभाष्येण च क्रियायोगे एव प्रथमायाः प्रवृत्त्या माता इति प्रथमायाः मातृसदृशीम् इत्यर्थे असाधुत्वादित्यास्तां तावत् इति। नाम अस्मिन् प्रयोगे कश्चन विचारः कृतः वर्तते। नाम हरीतकीं राजन् मातेव हितकारिणीं, प्रकृते मातरम् इव हितकारिणीम् इति कुतः नोच्यते? माता इव हितकारिणीम् इत्यत्र माता इति प्रथमा कुतः प्रयुक्ता इति वा न वा? यतोहि इव शब्देन हरीतक्या अत्र उपमा क्रियमाणा वर्तते। तर्हि कथं मातरम् इव हितकारिणीम् इति कुतो न उच्यते इति चेत् तस्य काचित् युक्तिः दर्शिता वर्तते। तिङ्समानाधिकरणे प्रथमा अभिहिते प्रथमा इति वार्तिकस्वारस्येन प्रथमायाः कारकविभक्तित्व उक्तिपरभाष्येण च क्रियायोगे एव प्रथमायाः प्रवृत्त्या, क्रियायोगे एव प्रथमायाः प्रवृत्तिः भवति। माता इति प्रथमायाः मातृसदृशीम् इत्यर्थे असाधुत्वात् इत्यास्तां तावत् इत्यस्मिन् अर्थे, अन्यथा असाधुत्वं स्यात्। अतः युक्त्या एषा प्रथमा अत्र साधिता वर्तते इति
कश्चन मूले अनुक्तः अपि विचारः उद्ग्रन्थस्थः, परन्तु प्रकृतसम्बद्धः एव विचारः तत्र व्याख्यात्रा उक्तः। समीचीनम्। इति एतत् सूत्रगतः कश्चन विशेषः भवति। एतावता केवलसमासस्थः अपि विचारः अत्र सम्पन्नः भवति। सम्यक्। इदानीम् अग्रे अत्र समासान्तरम् उच्यते। यद्यपि ग्रन्थे वयं पृथक्तया अत्र समासान्तरं न पश्यामः, परन्तु अव्ययीभावप्रपञ्चनम् अधुना आरब्धं भवति। तत्र सूत्रमेव आदौ तावत् उच्यमानं वर्तते। नाम अव्ययीभावसमासस्य अधिकारः तावत् आदौ अत्र उच्यमानः वर्तते। सम्यक्। अव्ययीभावः इति प्रथमाविभक्तेः एकवचनान्तम् इदं भवति। अधिकारोऽयम्, अयम् अधिकारः वर्तते। सम्यक्। ततः अग्रे उच्यते एकसंज्ञाधिकारे अपि अनया संज्ञया समाससंज्ञा न बाध्यते इति प्राक्कडारात् समासः इत्यत्र उक्तम्। अव्ययीभावः इत्यत्र प्रथमाविभक्तेः एकवचनमिति उक्तमेव। अस्य विग्रहः इतोपि ज्ञेयः। अभूततद्भावः अत्र वर्तते। अनव्ययम् अव्ययं भवति, एवं खलु। अव्ययीभावः इति नाम अनव्ययं यद् भवति, यद् अव्ययं नास्ति तत् प्रकृते अव्ययं सम्पद्यते। ईषद् अव्ययीभावस्य चर्चा अस्माभिः अव्ययप्रकरणे कृता। तत्र व्याख्यायां तत्तत्प्रसङ्गानुरोधेनापि काचित् चर्चा जाता एव। परन्तु अव्ययप्रकरणे तु विशेषेण तत्र काचित् चर्चा अस्माभिः कृता। अव्ययीभावश्च अव्ययीभावसमासनिष्पन्नपदानि यानि भवन्ति तानि अव्ययानि अथवा अव्ययपदवाच्यानि भवन्ति। सम्यक् इत्यस्ति। तत्र यथा उदाहरणाय उपकृष्णं, कृष्णस्य समीपम् इत्यर्थः भवति, एवं खलु। उपकृष्णम् इत्यत्र उप इति तु अव्ययम् अस्ति, अङ्गीकुर्मः। कृष्ण इति शब्दः अव्ययं नास्ति खलु। परन्तु अव्ययीभावसमासः अत्र वर्तते। निष्पन्नम् अत्र यत् पदं भवति तद् अव्ययं भवति। अव्ययीभावश्चेति अव्ययप्रकरणे अस्माभिः पठितं वर्तते। अतः अस्माकम् अत्र सः विषयः अपि स्मृतः अभूत्, अग्रिमापि काचित् स्पष्टता जाता वर्तते। सम्यक्। तर्हि तदेव उक्तं खलु, एकसंज्ञाधिकारेपि अनया संज्ञया समाससंज्ञा न बाध्यते। नाम समाससंज्ञायाः बाधः न भवति। समाससंज्ञा अपि भवति, प्राक्कडारात् समासः इति या पूर्वं कृता वर्तते। पुनः अव्ययीभावसंज्ञापि प्रकृते भवत्येव इति भावः इति प्राक्कडारात् समासः इत्यत्र व्याख्यात्रा स्वयमेव उक्तम्। अतः अन्यथा आकडारात् इति लघुसूत्रमेव कुर्यात्। कुतः प्राक्कडारात् समासः इति गुरुभूतं सूत्रं कृतम् इति चेत् तत्र इदमेव कारणं भवति। सम्यक्। अग्रे सूत्रम् आरभ्यते। अव्ययीभावसमासप्रकरणे यद्यपि तत्र अव्ययीभावः इति उक्तं खलु, अधिकारोऽयं कुतः क्वारभ्य इति चेत् इदं सूत्रं पश्यन्तु, पञ्चमं सूत्रमस्ति प्रकृते। तत्र अन्यपदार्थे च संज्ञायाम् इति सूत्रं यावत्
अयम् अधिकारः भवति। ततः परं तत्पुरुषः इति अधिकारः आरभ्यते। अतः अस्माभिः इतोपि तदेव नाम 21तमं सूत्रं यावत् अव्ययीभाव इतश्च आरभ्य अव्ययीभावसमासप्रकरणसम्बद्धानि सूत्राण्येव पठनीयानि वर्तन्ते। समीचीनम्। आम्, अव्ययं विभक्ति इति व्याख्याता इङ्गितं करोति। मूले सूत्रं सकृत् पठामः। अव्ययं विभक्तिसमीपसमृद्धिवृद्ध्यर्थाभावात्यया सम्प्रतिशब्दप्रादुर्भावपश्चाद्यथानुपूर्व्ययौगपद्यसादृश्यसम्पत्तिसाकल्यान्तवचनेषु इति वर्तते। सूत्रे द्वे पदे स्तः। अव्ययम् इत्येकं पदं भवति। इदं प्रथमा विभक्तेः एकवचनान्तं भवति। सम्यक्। विभक्तिसमीपसमृद्धिवृद्ध्यर्थाभावात्यया सम्प्रतिशब्दप्रादुर्भावपश्चाद्यथानुपूर्व्य यौगपद्यसादृशसम्पत्तिसाकल्यान्तवचनेषु इति बहुवचनान्तं पदं भवति सप्तम्याः विभक्तेः। प्रकृते विग्रहः कथम् इति चेत् विभक्तिश्च समीपञ्च समृद्धिश्च विरुद्धिश्च अर्थाभावश्च अत्ययश्च असम्प्रति च शब्दप्रादुर्भावश्च पश्चाच्च यथानुपूर्यञ्च यौगपद्यञ्च अनैव यथा च आनुपूर्यञ्च यौगपद्यञ्च सादृश्यञ्च सम्पत्तिश्च साकल्यञ्च अन्तवचनञ्च षोडश अर्थाः अत्र वर्तन्ते। विभक्तिसमीपसमृद्धिवृद्ध्यर्थाभावात्यया सम्प्रतिशब्दप्रादुर्भावपश्चाद्यथानुपूर्व्य यौगपद्यसादृशसम्पत्तिसाकल्यान्तवचनानि तेषु विभक्तिसमीपसमृद्धिवृद्ध्यर्थाभावात्यया सम्प्रतिशब्दप्रादुर्भावपश्चाद्यथानुपूर्व्य यौगपद्यसादृशसम्पत्तिसाकल्यान्तवचनेषु इति एवं प्रकारेण तत्र उच्यते। सम्यक्। अग्रे कथयति विभक्त्यर्थाद्यभावे अपि अपदिशम् इत्यादि नैव ततः पूर्वं किं कथयति मूले अव्ययं विभक्ति एवमेव सः सत्यं अपेक्षितमेव कथयति। अत्रापि योगविभागचर्चा अस्ति मित्राणि। सः सुपा इत्यत्रापि योगविभागः कृतः खलु। अत्रापि सूत्रद्वयं करिष्यते। अव्ययम् इत्येकं सूत्रं विभक्तिसमृद्धिः इति वचनेषु इत्यन्तं च अपरं सूत्रं। सम्यक्। किं कथयति पश्यन्तु। आम्, अपि च प्रकृते तद् सुबामन्त्रिते पराङ्वत्सरे इत्यतः सुपिति सः सुपा इति च अनुवर्तते। समर्थः पदविधिः इति अधिकारस्तु अस्ति एव। अस्तु, व्याख्याता किं कथयति इति पश्यामः। कथयति विभक्त्यर्थाद्यभावे अपि अपदिशम् इत्यादि साधयितुमाह। अग्रे एकः प्रयोगः साधयिष्यते अस्माभिः। दिशोः मध्ये अपदिशम् इति कश्चन प्रयोगः साधयिष्यते। सम्यक्। तत्र यः अर्थः वर्तते अथवा विग्रहं दृष्ट्वा यस्य अर्थस्य अनुभूतिः जायमाना वर्तते दिशोः मध्ये, सः अर्थः क्वापि विभक्त्यादिषु अर्थेषु नास्ति। वा न वा? विभक्त्यादिषु अर्थेषु सः अर्थः क्वापि नास्ति। सम्यक् कथयति इत्यादि साधयितुमाह। अव्ययमिति योगो विभज्यते इति मूले पश्यन्तु। अव्ययमिति योगो विभज्यते नाम योगविभागः क्रियते। सम्यक्। तत्र कथयति अत्र समर्थः पदविधिः इत्यतः समर्थग्रहणम् अनुवृत्तं तृतीयान्ततया विपरिणम्यते। समास इति अव्ययीभावः इति च अधिकृतं नाम अधिकारसूत्राणि अपि आयान्ति। तदाह अव्ययं समर्थेन नाम प्रथमं यत् सूत्रं कृतं अव्ययं तस्य अर्थः उच्यते मूले। कः? अव्ययं समर्थेन सह समस्यते इति। नाम अव्ययं यद्वर्तते तत् समर्थेन सुबन्तेन सह
समासं प्राप्नोति इति भावः। सोऽव्ययी भाव इति सः अव्ययी भावः भवति। सम्यक्। इति अव्ययम् इत्यस्य सूत्रस्य अर्थः। द्वितीयं सूत्रम् अस्माभिः अग्रे पठिष्यते। पश्यन्तु, अग्रे सूत्रं वर्तते खलु, प्रथमानिर्दिष्टं समासोपसर्जनं, तदनन्तरं किमस्ति, उपसर्जनं पूर्वं, तदनन्तरम् एकविभक्त्या पूर्वनिपाते, ततः गोस्त्रियोरुपसर्जनस्य, ततः नाव्ययीभावात् ततों तु पञ्चम्याः, ततः तृतीया सप्तम्योर्बहुलं। समीचीनं। तदनन्तरम् अव्ययीभावश्च। सम्यक्। तदनन्तरं आम्, ततः परम् अग्रे गत्वा तत्र नैव, ततः पूर्वमेव खलु क्वारब्धं विभक्ति इति सूत्रम्। आम्, तृतीया सप्तम्योर्बहुलम् इत्यत्रैव वक्ष्यति। विभक्ति इत्यादेरयमर्थः नाम विभक्तिसमीपसमृद्धिः इत्यादि द्वितीयं सूत्रं वर्तते, तस्य अयम् अर्थः। तदग्रे पठिष्यते। भवतु नाम। तर्हि सद्यः योगविभागानन्तरं तत्र मूले उक्तं खलु, सोऽव्ययीभाव इति कथयति, व्याख्याता कथयति। सः समासः अव्ययीभावसंज्ञः स्यात् इत्यर्थः कथयति। तथा च दिशयोः मध्यम् इति अश्वपदविग्रहे, आम्, दिशयोः मध्ये इति सत्यं सत्यं सत्यम्। अत्र आकारान्तशब्दः स्वीकृतः वर्तते। मया दिशोः मध्ये स्वीकृतं खलु। दिशि इति न, दिशा इति। भागुरिमते दिशा इत्यपि भवति खलु, पूर्वं पठितं खलु अस्माभिः, अव्ययप्रकरणे एव खलु पठितं। तन्मते दिशा इति टाबन्तम् आबन्तः अपि अयं प्रयोगः भवति इति पूर्वं पठितं खलु। अतः दिशा इति आकारान्तस्य दिशयोः मध्यम् इत्येवमत्र विग्रहः ज्ञेयः। सम्यक्। दिशयोः मध्यम् इति अश्वपदविग्रहे मध्यार्थकस्य अप इति अव्ययस्य दिशयोः इत्यनेन समाससंज्ञा इति। सम्यक् वा न वा? दिशयोः मध्ये इति अश्वपदविग्रह, स्वपदविग्रहविषये अश्वपदविग्रहविषये च पूर्वमुक्तं खलु। रूपं किं साधनीयं वर्तते? अपदिशं। विग्रहः कथं क्रियमाणः वर्तते? दिशयोः मध्यं। मध्यशब्दः समस्तपदे अस्ति वा? नास्ति। अत एव अश्वपदविग्रहस्य भवति। कथयति मध्यार्थकस्य अप इति अव्ययस्य, मध्यार्थकः मध्यार्थकम् अत्र अव्ययं किं वर्तते? आप इति वर्तते। सम्यक्। दिशयोः इत्यनेन समाससंज्ञः एवं खलु। तस्य दिशयोः इत्यनेन समाससंज्ञा भवति। कस्य? अप इत्येतस्य। कस्य? कथयति तस्य समासस्य अव्ययीभावसंज्ञा च सिद्धा। एवं खलु। तच्च अव्ययप्रकरणे पठितं खलु, अव्ययीभावश्च। कथयति तथा च समासत्वात् प्रातिपदिके, नाम लौकिकविग्रहः कः? दिशयोः मध्यम्। अलौकिकविग्रहः कः? अप अथवा दिशा ओस् अप। सम्यक्। एवमपि वक्तुं शक्यते, अप दिशा ओस् इत्यपि वक्तुं शक्यते। दिशा ओस् अप, अत्र नियमः नास्ति। सम्यक्। कथयति सुबोधातु प्रातिपदिकयोः इति सुब्लुकी सति दिशा अप इति स्थितं। नाम ओस् इति सुबः लुक् क्रियते, दिशा अप इति स्थितिः अस्माकं सविधे लब्धा भवति। कथयति अत्र उपसर्जनकार्यं वक्ष्यन् उपसर्जनसंज्ञामाह। उपसर्जनकार्यम् अग्रे वक्ष्यति। किम्? उपसर्जनं पूर्वं, नाम उपसर्जनसंज्ञकस्य प्राक् प्रयोगः भवति इति। अतः उपसर्गसंज्ञामाह नाम उपसर्गसंज्ञां कथयति। प्रथमा निर्दिष्टं, नाम अग्रे सूत्रं वर्तते। नाम इदानीं दिशा अप इत्यनयोः मध्ये कस्य पूर्वं प्रयोगः कर्तव्यः इति अयं विषयः ज्ञातव्यः वर्तते। अतः यद्यपि अस्माकं पुरतः यद् उदाहरणं वर्तते अपदिशं, तत्र अप इत्येतस्यैव प्राक् प्रयोगः भवति, परन्तु तत्र अपदिशम् इति तत्र नाम अप इत्यस्य एव पूर्वप्रयोगः कथं निर्णीयते? भूतपूर्व इत्यत्र तु
भूतपूर्वचरटिति पाणिनेः सूत्रं दृष्टं भूतशब्दस्य प्राक्प्रयोगः कृतः, परन्तु प्रकृते अप इत्यस्य कथं पूर्वप्रयोगः इति चेत् तदुच्यते। सूत्रं वर्तते प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यस्ति। प्राथमिकं सूत्रम् अर्थात् प्रथमाध्यायस्थमिदं सूत्रं भवति। तत्र प्रथमानिर्दिष्टम् इति पदं प्रथमं भवति, प्रथमान्तञ्च भवति, प्रथमाविभक्त्यन्तञ्च भवति। समासे इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। उपसर्जनम् इति अपि प्रथमान्तं भवति। सम्यक् इत्यस्ति। ततः प्रकृते किं किम् अनुवर्तते तद्द्रष्टव्यं वर्तते। अत्र अनुवृत्तिविशेषस्य अपेक्षा नास्ति, सूत्रेव सूत्रार्थः सन्निहितः वर्तते। अस्तु, तत्र प्रथमानिर्दिष्टमित्यस्य विग्रहः तु ज्ञेयः। प्रथमया निर्दिष्टं प्रथमानिर्दिष्टं। सम्यक्। समासे नाम समासे, समासः कः? प्रकृते यः समासः, समासाधिकारः यः प्राकडारासमासः इत्यतः आरब्धः कडाराः कर्मधारये इति सूत्रात् च पूर्वं भविष्यति। सम्यक्। अतः समासे प्रथमया निर्दिष्टं यद्वर्तते तस्य उपसर्जनसंज्ञा भवति इति। नाम समासशास्त्रं यद्वर्तते अस्माकं, समासशास्त्रं प्राकडारासमासः इत्यतः आरभ्य कडाराः कर्मधारये इत्यतः पूर्वं वर्तते। तत्र समासविधायकेषु सूत्रेषु अथवा समासशास्त्रविधायकेषु समासशास्त्रीयेषु सूत्रेषु अथवा समासशास्त्रं नाम समाससूत्राणि तावदेव, अथवा समाससूत्रं किञ्चन, तत्र यत् प्रथमान्तं वर्तते पदं, तेन प्रथमान्तेन पदेन यन्निर्दिष्टं भवति विग्रहे तस्य उपसर्जनसंज्ञा भवति। कालक्रमेण ज्ञास्यते। उदाहरणे अत्रैव ज्ञास्यते। कथयति, ननु समासे प्रथमानिर्दिष्टम् उपसर्जनमिति व्याख्याने असम्भवः। इत्थं व्याख्यानं कर्तुं न शक्यते। समासे सति सुपोधातुप्रातिपदिकयोः इति प्रथमायाः लुप्तत्वात् प्रथमैव तत्र न तिष्ठति। वा न वा, नाम यस्य उदाहरणविशेषस्य समासः कृतः वर्तते तत्र प्रथमैव न तिष्ठति, तस्याः तु लुक् भवति। कथयति, समासे चिकीर्षिते प्रथमानिर्दिष्टमिति व्याख्याने तु यदि एवं व्याख्यानं क्रियते, किं समासे चिकीर्षिते इति व्याख्याने तु कृष्णश्रितः इत्यत्र विग्रहे कृष्णशब्दस्य द्वितीयानिर्दिष्टत्वात् उपसर्जनत्वं न स्यात्। सम्यक्। द्वितीयानिर्दिष्टत्वात् प्रकृते उपसर्जनत्वं न स्यादेव, वा न वा। यदि कृष्णमिति निर्दिष्टत्वं भवति। श्रितशब्दस्य प्रथमानिर्दिष्टत्वात् उपसर्जनत्वं स्यात्। यतो श्रित इत्यत्र प्रथमा श्रूयते। अतः इत्थमपि व्याख्यातुं न शक्यते प्रथमानिर्दिष्टं समासे उपसर्जनम् इत्यत्र उभयथापि इदं व्याख्यानम् असङ्गतम्। अनिष्टता एव भवति, इष्टता तु या कापि न जायते। कथयति, अतो व्याचष्टे, अतः व्याख्याति किं समासशास्त्रे इति मूले अवलोक्यताम्। समासशास्त्रे प्रथमानिर्दिष्टम् उपसर्जनसंज्ञं स्यात्। कथयति, समासपदं समासविधायकशास्त्रपरमिति भावः। नाम सूत्राणि, समासविधायकं शास्त्रं किं, समासविधायकं सूत्रं, समासविधायकः सूत्रविशेषः, अव्यं विभक्तिसमीपसमृद्धिः इति यथा वर्तते। एवं खलु इति भावः। कथयति, एवञ्च द्वितीयाश्रितादिप्रतिपदात्यस्तप्राप्तापन्नैः इति समासविधायकशास्त्रे द्वितीयान्तस्यैव कृष्णशब्दस्य द्वितीया इति प्रथमानिर्दिष्टत्वात् उपसर्जनत्वम् अवगम्यते किल। द्वितीयाश्रितादि इत्यादिसूत्रे प्रथमान्तं पदं किमस्ति, द्वितीया इति वर्तते। तेन द्वितीयान्तेन विग्रहे कृष्णन् श्रितः इति नैव, तेन प्रथमान्तेन द्वितीया इति पदेन विग्रहे
कृष्णम् इति यद्वितीयान्तं वर्तते तन्निर्दिष्टं भवति, तस्य उपसर्जनसंज्ञा भवति इति महता यत्नेन अतीव स्थिरबुद्ध्या अतीव एकाग्रबुद्ध्या च अयं विषयः अत्रैव अस्माभिः सुष्ठुतया श्रोतव्यः सम्यक् इत्यस्ति। कथयति एवञ्च अव्ययम् इति समासविधौ नाम अव्ययम् इति यत् प्रथमं सूत्रम् अस्माभिः कृतं वर्तते, अप इत्यस्य प्रथमानिर्दिष्टत्वात् उपसर्जनत्वं स्थितम्। एवं खलु, अप इत्यस्य प्रथमानिर्दिष्टत्वात् उपसर्जनत्वम्, उपसर्जनसंज्ञा भवति इति भावः सम्यक् इत्यस्ति। ततः इदानीम् अग्रे अग्रे अनुभवः भविष्यति। सद्यः किञ्चित् श्रुतम् अथवा पूर्वमेव लघुकौमुद्यां वा प्रथमावृत्तौ वा भवद्भिः अयं विषयः स्पष्टीकृतः स्यात्, तर्हि तु इतोपि स्पष्टता अत्र जाता स्यात्। तथापि किञ्चित् पूर्णतया स्पष्टता न जाता, तर्हि तत्र तत्र स्मारयिष्यामः। यतोहि बहूनि समासविधायकानि सूत्राणि आगमिष्यन्ति, तेषु नूनमेव प्रथमान्तं पदं भवति। तेन प्रथमान्तेन पदेन विग्रहे यस्य निर्देशः कृतः भवति तस्य उपसर्जनसंज्ञा भवति, तस्यैव च पूर्वनिपातः अग्रिमसूत्रद्वारा वक्ष्यते। समीचीनम्। अतः तत्सर्वम् अपि अनुपदमेव स्फुटीभविष्यति। सम्यक् अग्रे सूत्रं भवति। उपसर्जनं किं भवति इति ज्ञातम्। इदानीं तस्य उपसर्जनस्य कर्तव्यं किं वर्तते तदधुना उच्यते। उपसर्जनं पूर्वम् इत्युच्यते व्याख्यात्रापि मूले अपि। द्वैतीकम् इदं सूत्रम्, अर्थात् द्वितीयाध्यायस्थं द्वितीयः पादः भवति, त्रिंशञ्च इदं सूत्रं भवति। सम्यक् तत्र कथयति प्राक्कडारात् समास इत्यधिकृतं तस्य अधिकारो भवति। सम्यक् अपि च आम् अग्रे कथयति समासे इति प्रथमान्तं योग्यतया सप्तम्यन्तं विपरिणम्यते। तत्र उपसर्जनं पूर्वं, समासे उपसर्जनं प्राक् प्रयोज्यं। सत्यं सत्यं नाम प्राक्कडारात् समासः इत्यतः समासः इति प्रथमान्तं वर्तते खलु, तत्र क्व प्राक्कडारात् समासः इत्यत्र, परन्तु तत्र विद्यमानं सप्तम्यन्तं, तत्र विद्यमानं प्रथमान्तं योग्यतया योग्यता नाम सम्बन्धविशेष अन्वयस्य योग्यताविशेषद्वारा सप्तम्यन्तं विपरिणम्यते, नाम सप्तम्यन्ततया तस्य अत्र लाभो भवति। तद्व्याख्यानं, व्याख्यानञ्च प्रयोगशरणं। सम्यक् तदाह समासे उपसर्जनं प्राक् प्रयोज्यमिति इत्यस्ति। सम्यक् समासे अर्थात् समासशास्त्रे उपसर्जनसंज्ञकं यद् वर्तते तत् प्राक् प्रयोज्यं, तस्य प्राक् प्रयोगः कर्तव्यः इति भावः। सम्यक् इत्यस्ति। समीचीनं। ततः अग्रे उच्यते पूर्वम् इत्यस्य पूर्वं प्रयोज्यम् इत्यर्थः इति भावः। एवं खलु? एवमस्ति, नाम प्रागेव प्रयोगः कर्तव्यः इति भावः इति कथयति। एवञ्च प्रकृते अप इत्यस्य पूर्वं प्रयोगनियमः सिद्धः इत्युच्यते। अपदिशा इति स्थितम् इति एतावता आयाति। नाम अप इत्यस्य अस्माभिः पूर्वप्रयोगः कर्तव्यः, तदर्थं नियमाः कृताः, शास्त्रम् अस्ति अस्माकं सविधे। आदौ अस्माभिः उपसर्जनं नाम किमिति ज्ञातं, ततः तत्र उपसर्जनं पूर्वम् इत्यपि ज्ञातम्। अतः तत्र
अपदिशा इति अस्माभिः एतावता साधितं। सम्यक्। कथयति अत्र दिशाशब्दस्यापि उपसर्जनत्वम् आह। सम्यक्। इदानीम् अन्यदपि उपसर्जनत्वम् उच्यते। अप इत्यस्य तु उपसर्जनत्वम् अस्ति एव, परन्तु दिशा इति यद्वर्तते खलु तस्यापि उपसर्जनत्वं वर्तते। तर्हि केचन भ्रमाः बुद्धौ जायेरन्नत्र। भोः, उपसर्जनं पूर्वमित्यनेन अप इत्यस्य उपसर्जनत्वं भवता प्रतिपादितं, सम्यक्। इदानीं पुनः कथयति दिशा इत्यस्यापि उपसर्जनत्वं वक्तव्यं। यदि दिशा इत्येतस्यापि उपसर्जनत्वं स्यात् तर्हि उभयोः उपसर्जनसंज्ञकयोः मध्ये कस्य पूर्वनिपातः? उपसर्जनं पूर्वमिति यदि उक्तं तर्हि तु दिशा अपि उपसर्जनं वर्तते, अप इत्यपि उपसर्जनं वर्तते, उभयोः अपि पूर्वनिपातः स्यात्। एवं खलु? इति किल दिशाशब्दस्यापि उपसर्जनत्वमाह एकविभक्ति इति। सम्यक्। तत्र सूत्रम् आरभ्यते। एकविभक्ति च पूर्वनिपाते इत्यस्ति। अस्य उपसर्जनत्वस्य भिन्नं प्रयोजनं वर्तते, तद् अनुपदमेव स्फुटीभविष्यति। आदौ वयं सावधानम् अत्र श्रोष्यामः। किं? यत् प्रकृते तत्र किमर्थं नाम आदौ तु इदं कीदृशम् उपसर्जनं वर्तते। पूर्वं यद् उपसर्जनं पठितम् इदं च उपसर्जनम् अधुना पठिष्यते, तयोः मध्ये कश्चन भेदः अस्ति वा इत्यत्र अवधानं कर्तव्यम्। समीचीनं। कथयति अस्तु सूत्रं पठामः। एकविभक्ति च पूर्वनिपाते इति। एकविभक्ति इति तत्र प्रथमाविभक्तेः एकवचनान्तं पदं भवति नपुंसकलिङ्गे। च इति अव्ययपदं भवति। अपूर्वनिपाते इति सप्तमीविभक्तेः एकवचनं भवति। सम्यक्। तत्र प्रकृते एकविभक्ति इत्यस्य विग्रहः ज्ञेयः। एका विभक्तिः यस्य तद् एकविभक्ति। सम्यक्। बहुव्रीहि समासः भवति। अत्र अपूर्वनिपाते इत्यत्रापि समासः विग्रहः ज्ञेयः। पूर्वश्चासौ निपातश्च पूर्वनिपातः। सम्यक्। कर्मधारयः भवति। न पूर्वनिपातः अपूर्वनिपातः तस्मिन् अपूर्वनिपाते इति नञ्तत्पुरुषसमासः च अत्र भवति। सम्यक्। ततः अग्रे उच्यते व्याख्यात्रा प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यतः समासे तत्र सप्तम्यन्तमस्ति। समासे शाकल्यलोपः तत्र भवति इति उपसर्जनम् इति च अनुवर्तते। यतोहि साक्षात् अग्रिममेव सूत्रं वर्तते अष्टाध्याय्यां। कथयति समासे इत्यनेन विग्रहवाक्यं लक्ष्यते। सम्यक्। एकैव विभक्तिः यस्य तद् एकविभक्ति नपुंसकलिङ्गे अस्ति, अतः विभक्तिश्रवणं न भवति, तस्य लोपः भवति नपुंसकाच्च। एवं खलु पूर्वं पठितं खलु। नियतविभक्तिकम् इति यावत् नाम यस्य नियता काचित् विभक्तिः भवति। एकशब्दः नियतार्थपर्यायः प्रकृते। एवं खलु। नियतविभक्तिकम् इति यावत्। एवञ्च विग्रहे यन्नियतविभक्तिकं तत्पूर्वनिपातभिन्नकार्ये कर्तव्ये उपसर्जनं स्यादित्यर्थः। विग्रहे यन्नियतविभक्तिकं तत्पूर्वनिपातभिन्नकार्ये कर्तव्ये। अत्र पूर्वनिपातः उद्देश्यं नास्ति। अस्य उपसर्जनत्वस्य प्रयोजनं पूर्वनिपातः नास्ति।
तत्तु प्रथमानिर्दिष्टं समासे उपसर्जनम् इत्यनेन विहितस्य उपसर्जनत्वस्य प्रयोजनं वर्तते। किम् उपसर्जनं पूर्वमित्यस्य पूर्वनिपातः स्यात्। अत्र किमुक्तं तत्पूर्वनिपातभिन्नकार्ये कर्तव्ये इत्युक्तं प्रकृते। सम्यक् एवं खलु। उपसर्जनं स्यात् नाम तादृशस्य एकविभक्तिकं यद् वर्तते तस्य अपि उपसर्जनसंज्ञा भवति। कथम् एकविभक्तिकत्वं भवति इति अयं विषयः इतोपि अचिरेण एव स्पष्टतां प्राप्स्यति। सम्यक् फलितमाह विग्रहे यन्नियतेति सूत्रार्थः द्रष्टव्यः। विग्रहे यन्नियतविभक्तिकं तदुपसर्जनसंज्ञं स्यात्। सम्यक् कथयति न तु तस्य पूर्वनिपातः सूत्रे एव उक्तं साक्षादेव उक्तम् अपूर्वनिपाते नाम अस्य एतादृशस्य नियतविभक्तिकस्य पूर्वनिपातः न भवति। उपसर्जनसंज्ञा भवति, पूर्वनिपातः न भवति। परन्तु उपसर्जनत्वे भेदः अस्ति। अत्र प्राक् पठित उपसर्जनत्वापेक्षया। सम्यक् एवमस्ति। ततः अग्रे उच्यते निष्कौशाम्बिशब्द उदाहरणं नाम अत्र निष्कौशाम्बिशब्दः उदाहरणं भवति। यद्यपि अस्माभिः यद् उदाहरणमारब्धं वर्तते तदपि उदाहरणमस्ति। किम् अपदिशा वस्तुतः संक्षेपेण वदामि भवन्तः जानीरोपि अपदिशा इत्यत्र दिशा इत्यस्यापि उपसर्जनसंज्ञाद्वारा अपूर्वनिपाते तस्य पूर्वनिपातस्तु न भवति। पूर्वनिपातस्तु अप इत्यस्यैव भवति। गोस्त्रियोरुपसर्जनस्य इत्यनेन सूत्रेण दिशा इति स्त्रीप्रत्ययान्तस्य ह्रस्वविधानं प्रयोजनं भवति। अचिरेण पठिष्यते। अतः उपसर्जनभूतस्य दिशा इत्येतस्य ह्रस्वः भवति। आ इत्यस्य स्थाने अ इति आगच्छति। उपदिशा इति पठ्यते इति भावः। सम्यक् परन्तु अधिकस्पष्टतायै उदाहरणान्तरमादाय प्रकृते व्याख्याता कथयन्नस्ति। निष्कौशाम्बिशब्दः उदाहरणं कथयति तत्र कौशाम्ब्याः निष्क्रान्तः निष्क्रान्तं निष्क्रान्तेन निष्क्रान्ताय निष्क्रान्तात् निष्क्रान्तस्य निष्क्रान्ते इति विग्रहेषु निरादयः क्रान्ताद्यर्थे पञ्चम्या इति समासे निष्कौशाम्बिः निष्कौशाम्बिं निष्कौशाम्बिना इत्यादि इति स्थितिः। पश्यन्तु कः बहवः नाम बहवः विग्रहाः दर्शिताः। कौशाम्ब्याः निष्क्रान्तः इति विग्रहं कुर्वन्तु, कौशाम्ब्याः निष्क्रान्तम् इति विग्रहं कुर्वन्तु, कौशाम्ब्याः निष्क्रान्तेन कौशाम्ब्याः निष्क्रान्ताय कौशाम्ब्याः निष्क्रान्तात् कौशाम्ब्याः निष्क्रान्तस्य कौशाम्ब्याः निष्क्रान्ते। एवं खलु। निष्क्रान्तशब्दे विभक्तिपरिवर्तनं सर्वत्र दृश्यते। कौशाम्बी इति शब्दे तु न क्वापि परिवर्तनमस्ति। सम्यक् इत्युच्यते। सम्यक् कथयति अत्र कौशाम्बिशब्दः एव विग्रहे नियतविभक्तिकः तदेव कथयति। नाम सर्वविधमपि विग्रहं करोतु नाम कौशाम्बिशब्दः एव नियतविभक्तिः नाम पञ्चम्यन्तः एव वर्तते। कदा निरादयः क्रान्ताद्यर्थे पञ्चम्या इति समासप्रकरणे इदं वार्तिकमपि अग्रे पठिष्यते। भिन्नसमासः यदि अस्ति तदा कौशाम्बीशब्दात् भिन्ना विभक्तिः शक्या। परन्तु प्रकृते एतद् वार्तिकसन्दर्भे कौशाम्बीशब्दः पञ्चम्यन्ततामेव भजते। तत्र परिवर्तनं नास्ति। परन्तु निरशब्दः यस्मिन् अर्थे प्रयुज्यते तत्र विभक्त्यन्तरं दृश्यते, कर्तुं शक्यते, अनिष्टता अपि न भवति। निष्क्रान्तार्थे निरप्रयुज्यते। अतः तत्र निष्क्रान्तं निष्क्रान्तेन निष्क्रान्ताय निष्क्रान्ता निष्क्रान्तस्य निष्क्रान्ते इति एवं रीत्या विभक्तिभेदः अथवा विभक्तिपरिवर्तनं शक्यं कर्तुं, परन्तु प्रकृते तु न भवति। सम्यक् कथयति इति किं कथयति कौशाम्बिशब्दः एव विग्रहे नियतविभक्तिकः इति तस्य उपसर्जनत्वम् अनेन भवति। अनेन केन एकविभक्तिजा पूर्वनिपाते इत्यनेन सूत्रेण इति भावः। अग्रे कथयति समासशास्त्रे कौशाम्बिशब्दस्य पञ्चमीनिर्दिष्टत्वमेव। एवं खलु। समासशास्त्रं किमस्ति? तत्र निरादयः क्रान्ताद्यर्थे पञ्चम्या इति वर्तते खलु। अतः कौशाम्बीशब्दः यः वर्तते
तस्य पञ्चमी निर्दिष्टत्वं वर्तते, न तु प्रथमानिर्दिष्टत्वम् इति। प्रथमानिर्दिष्टमिति अनेन उपसर्जनत्व अप्राप्तौ वचनम्। अतः प्रथमानिर्दिष्टं समासे उपसर्जनम् इत्यनेन उपसर्जनत्वं न प्राप्यते, अतः अत्र इदम् एकविभक्तिचापूर्वनिपात इति उच्यते। तर्हि तत्र कौशाम्बी शब्दस्य अनेन उपसर्जनत्वे अपि न पूर्वनिपातः। कुतः अपूर्वनिपाते इत्युक्तं खलु। तर्हि तत्तद्विभक्त्यन्तैः एव समासः इति इदमेव सूत्रं प्रमाणम्। नाम विविधाभिः नाम भिन्नाभिः विभक्तिभिरपि समासः शक्यः कर्तुं तत्र इदमेव सूत्रं प्रमाणं वर्तते, एकविभक्तिचा पूर्वनिपाते। नाम नूनमेव विग्रहे तर्हि तत्तद्विभक्तिषु नाम विभक्त्यन्तरेषु अन्यत् किञ्चन पदमपि भवति अथवा शक्यते। एकस्मिन् समासे एकं तु नियतविभक्तिकम्, अपरञ्च यत् पदं भवति तत्र विभक्त्यन्तरं सुतरां न शक्यते इति नास्ति इत्येतस्मिन् सिद्धान्ते इदमेव सूत्रं किम् एकविभक्तिचा पूर्वनिपाते प्रमाणं भवति इति भावः। कथयति तुल्यार्थे रतलोपमाभ्यां तृतीयान्यत्रस्यामिति पूर्वं पठितं खलु इति सूत्रे भाष्ये स्पष्टमिदम्। एवं खलु। अग्रे कथयति प्रथमान्तपदेन एव समासः इति अनेकम् इति सूत्रे भाष्ये स्थितम्। प्रथमानिर्दिष्टं समास उपसर्जनम्। अग्रे कथयति प्रकृते च दिशयोः मध्यः मध्यं मध्येन इत्यादि विग्रहवाक्येषु मध्येन किं तत्र चतुर्थ्यन्तमपि भवितुमर्हति। मध्याय दिशयोः मध्यस्य दिशयोः मध्ये एवं खलु इत्यादि विग्रहवाक्येषु दिशाशब्दस्य नियतविभक्तिकत्वात् दिशाशब्दस्तु नियतविभक्तिकत्वमेव भजते। समासविधौ प्रथमानिर्दिष्टत्वाभावे अपि अनेन उपसर्जनत्वं भवति। सम्यक् अनेन सूत्रेण उपसर्जनत्वं तत्र भवति इति भावः। पूर्वनिपातस्तु न भवति इति स्थितम्। एवं खलु। तत्र तु सूत्रे एव उक्तम् अपूर्वनिपाते, अतः पूर्वनिपातप्रसङ्गस्तु अत्र नास्ति। एवं खलु इति कश्चन विशेषः अत्र वर्तते। अधुना दिशा इत्यस्यापि उपसर्जनसंज्ञा ज्ञाता, परन्तु अनेन प्रकारेण नाम एकविभक्तिचा पूर्वनिपाते इत्यनेन सूत्रेण विहितस्य उपसर्जनत्वस्य भिन्नं प्रयोजनम्, अपि च तत्र भिन्नं प्रयोजनमपि भिन्नं स्वरूपमपि। प्रथमानिर्दिष्टं समासे उपसर्जनम् इत्यनेन विहितस्य उपसर्जनत्वस्यापि भिन्नः एव प्रकारः। सम्यक्। आम्, ततः इदानीं द्वितीयं यत् उपसर्जनत्वम् उक्तं तस्य प्रयोजनं किम् तदर्थमग्रिमं सूत्रमत्र पठ्यते। तच्च सूत्रम् इत्थं गोस्त्रियोरुपसर्जनस्य इत्यस्ति। तत्र गोः नैव गोस्त्रियोः इति प्रथमं पदं भवति। षष्ठीविभक्तेः द्विवचनान्तमिदं भवति। उपसर्जनस्य इदं षष्ठीविभक्तेः एकवचनस्य भवति, एकवचनान्तं भवति। गौश्च स्त्री च गोस्त्रियौ तयोः गोस्त्रियोः इति उच्यते। उपसर्जनस्य इति षष्ठीविभक्तेः एकवचनान्तं भवति। सम्यक् इत्यस्ति। प्रकृते कथयति व्याख्याता ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यतः ह्रस्वः इति प्रातिपदिकस्य इति च अनुवर्तते। ह्रस्वः इत्यस्यापि अनुवर्तनं भवति, प्रातिपदिकस्य इत्यस्यापि अनुवर्तनं भवति। सम्यक्। उपसर्जनस्य इति गोस्त्रियोर्विशेषणं प्रत्येकाभिप्रायम् एकवचनम्। उपसर्जनस्य गोस्त्रियोः इति तु द्विवचनं वर्तते, उपसर्जनस्य इति एकवचनं कुतः इति चेत् प्रत्येकाभिप्रायम् एकवचनम् अत्र प्रयुज्यते बहुभिः। एवं खलु। बहुभिः न क्षन्तव्यः, सूत्रकारेण। उपसर्जनस्य गोशब्दस्य इति भावः, उपसर्जनस्य स्त्रीप्रत्ययान्तस्य इति च भावः
इति अत्र विवक्षितं वर्तते। कथयति स्त्रीशब्देन स्त्रीप्रत्ययो गृह्यते। प्रकृते स्त्रीप्रत्ययस्य ग्रहणं भवति। कथयति प्रत्ययग्रहणपरिभाषया तदन्तविधिः। नाम स्त्रीशब्देन प्रत्ययस्य ग्रहणं भवति इति कृत्वा प्रकृते प्रत्ययः नाम स्त्रीशब्देन स्त्रीप्रत्ययस्य ग्रहणं भवति कुतः? व्याख्यानबलात्। एवं खलु? व्याख्यानञ्च प्रयोगशरणम्। एवं खलु? प्रत्ययः चेत् गृहीतः तर्हि प्रत्ययग्रहणे तदन्तविधिः भवति। प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति परिभाषया। अतः स्त्रीप्रत्ययान्तशब्दः अत्र ग्राह्यः इति। एवं खलु? ततः कथयति उपसर्जनभूतस्य गोशब्दस्य स्त्रीप्रत्ययान्तस्य च इति लभ्यते। एवं खलु? अग्रे कथयति तदुभयं प्रातिपदिकस्य विशेषणं तदन्तविधिः इत्युच्यते। तदाह उपसर्जनम् इत्यादिना सूत्रार्थः द्रष्टव्यः। उपसर्जनं यो गोशब्दः स्त्रीप्रत्ययान्तञ्च तदन्तस्य प्रातिपदिकस्य ह्रस्वः स्यात् इति कथयति। अत्र च शास्त्रीयमेव उपसर्जनं गृह्यते, न तु अप्रधानमात्रम् इति। क्व गोस्त्रीयोरुपसर्जनस्य कुमारीम् इच्छन् कुमारीव आचरन् ब्राह्मणाः कुमारीत्यत्र अप्रसङ्गात् इत्यस्ति। अतः प्रकृते शास्त्रीयमेव गोपसर्जनत्वं गृह्यते। नाम यदि अत्रापि अप्रधानमात्रम् उपसर्जनं नाम अप्रधानार्थपरकम् उपसर्जनं गृहीतं तर्हि कुमारीम् इच्छन् अथवा कुमारीम् आचरन् ब्राह्मणः अपि कुमारी भवति इत्यत्रापि उपसर्जनत्वात् ह्रस्वः स्यात्। कुमारिः इति अनिष्टं रूपं स्यादिति भावः। सम्यक्। तर्हि ह्रस्वः जातः अपदिशा इति साधितं वा न वा गोस्त्रीयोरुपसर्जनस्य। यतोहि दिशा इत्यस्यापि उपसर्जनसंज्ञा उक्ता, एकविभक्तिचापूर्वनिपातितस्य ह्रस्वः उक्तः, अपदिशा इति च जातम्। एवं खलु? अग्रे उच्यते अव्ययीभावश्च इति अव्ययत्वमिति। मूले पश्यन्तु अव्ययीभावश्च इदं सूत्रम् अव्ययप्रकरणे पठितं भवन्तः स्मरेयुः। तत्र कानिचन उदाहरणानि अपि दृष्टानि आसन् इत्यपि भवन्तः स्मरेयुः। सम्यक्। कथयति तथा च अव्ययीभावसमासात् उत्पन्नानां सुपाम् अव्ययादाप्सुपः इति लुक् स्यादिति शङ्कायाम् आह इति। नाम अव्ययत्वमस्ति चेत् इदानीं विशिष्टत्वात् पुनः सुबुत्पत्तिः जायते खलु। अपदिशम् इति भवति खलु, सुप्रत्ययः तस्य स्थाने अम्, पुनः तत्र अपदिशम् इति खलु रूपं साध्यते। परन्तु अव्ययीभावश्चित्तेन अव्ययत्वं यदा विहितं तदा अव्ययादाप्सुपः इत्यपि खलु सूत्रं पठितम् अव्ययप्रकरणे। अतः तेन सूत्रेण प्रकृते लोपः खलु स्यात् वा न वा? तर्हि अपदिश इत्येव स्यात्। परन्तु इष्टं तु अपदिश इति नास्ति, अपदिशम् इति इष्टम् अस्ति। अतः तदर्थं प्रकृते किं कर्तव्यं? लुक् स्यात् इति शङ्कायामाह। अतः कथयति किं कथयति नाम तत्र अग्रे विधानविशेषः उच्यते। किं सूत्रं वर्तते नाव्ययीभावादतों त्वपञ्चम्याः इत्यस्ति। तत्र न इति अव्ययपदं भवति, अव्ययत्वं भजते, प्रथमं पदं भवति। अव्ययीभावात् इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं भवति। अतः इत्यपि अत् इति शब्दस्य पञ्चमीविभक्तेः एकवचनान्तं भवति। अम् इति प्रथमान्तं भवति। तु इति अव्ययं भवति। अपञ्चम्याः इति तु षष्ठ्यन्तं भवति। अतः न अव्ययीभावात् अतः अम् तु अपञ्चम्याः इत्येवं षट् पदानि अस्मिन् सूत्रे भवन्ति। सम्यक्।
अपि च अव्ययादाप्सुपः इत्यस्मात् सूत्रात् तत्र सुपः इति नक्षत्रियार्हणितो योनिलुगुणयोः इत्यतः लुगिति च अनुवर्तते इति कथयिष्यति व्याख्याता। अस्तु, अग्रे अस्य सूत्रार्थं व्याख्याता गतञ्च विचारम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठश्च अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यवणो विभुर्विजयतेतरां पूर्वार्धे क्षन्तव्यः। अयं तु उत्तरार्धस्य मङ्गलं मया उक्तं, पुनः वदामि। मुनित्रयन्नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च समासेषु अव्ययीभावसमासप्रकरणस्यास्य तृतीयः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।